विंशः सर्गः रावणानूनयः सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः मां दृष्ट्वा नागणासोरो गुहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि कामये त्वां विशालाक्षि बहुमन्यस्व मां प्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह केचिन्मनुष्या वा राक्षसा कामरूपिणः व्यपसर्पतु ते सीते भयं मत्तसमुत्थितम् स्वधर्मो रक्षसां भीरु सर्वथैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमत्य वा एवं चैतदकामां तु न त्वां स्पृक्ष्यामि मैथिली कामं कामशरीरे मे यथा कामं प्रवर्ततां देवि नेह भयं कार्यं मयि विश्वसिहि प्रिये प्रणयस्व च तत्त्वेन मैवं भूः शोकलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम् अस्तानेऽप्युपवासश्च नैतान्यौपयिकानि ते विचित्राणि च माल्यानि चन्दनान्यगरूणि च विविधानि च वासांसि दिव्यान्याभरणानि च महार्हाणि च पाणानि शयनान्यासनानि च गीतं नृत्तं च वाद्यं च लभ मां प्राप्य मैथिली स्त्रीरत्नमसि मैवं भोः कुरु गात्रेषु भूषणं मां प्राप्य हि कथं नु स्यास्त्वमनर्हा सुविग्रहे इदं ते चारु सञ्जातं यौवनं व्यतिवर्तते यदतीतं पुनर्नैति स्रोतः शीघ्रमपामिव त्वां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृक् न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने त्वां समासाद्य वैदेही रूपयौवनशालिनीं कः पुमानतिवर्तेत साक्षादपि पितामहः यद्यत् पश्यामि ते गात्रं सीतां सुसदृशानने तस्मिन् प्रतिश्रोणि चक्षुर्मम निबध्यते भव मैथिलि भार्या मे मोहमेनं विसर्जय बह्वीनामुत्तमस्त्रीणां ममाग्रमगिषी भव लोकेभ्यो यानि रत्नानि सम्प्रमत्य हृतानि मे तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनी नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे सुमहद्वीर्यम् अप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्ना मया विमृदितध्वजाः अशक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छमां क्रियतामद्य प्रतीकर्म तवोत्तमम् सप्रभान्यवसज्यन्तां तवाङ्गे भूषणानि च साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्मणा प्रतीकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुङ्क्ष्व भोगान् यथा कामं पिब भीरुरमस्व च यथेष्टं च प्रयच्छत्वं पृथिवीं वा धनानि च रमस्व मयि विस्रब्धा दृष्टमाज्ञापयस्व च मत्प्रभावाल्ललन्त्याश्च
ललन्तां बान्धवास्तव वृद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे क्षीरवाससा निक्षिप्तविजयो रामो गदश्रीर्वनगोचरः व्रतीस्तण्डीलशायी च शङ्खे जीवति वानवा न हि वैदेहि रामस्त्वां द्रष्टुं वापि उपलप्स्यते पुरोबलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः हिरण्यकशिपु कीर्तिम् इन्द्र हस्तगदामिव चारुस्मिते चारुदती चारुनेत्रे विलासिनी मनोहरसि मे भीरु सुपर्णपन्नगं यथा क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिं नोपलभाम्यहम् अन्तःपुरनिवासिन्यः स्त्रियः सर्वगुणान्विताः यावत्यो मम सर्वासाम् ऐश्वर्यं कुरु जानकी मम ह्यसितकेशान्ते त्रैलोक्यम् अवरा स्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वैश्रवणे शुभ्रो रत्नानि च धनानि च तानि लोकां च शुश्रोणि मां च भुङ्क्ष्व यथा सुखम् न रामस्तपसा देवी न बलेन न विक्रमैः न धनेन मया तुल्यस्तेजसा यशसापि वा पिब विहर रमस्व भुङ्क्ष भोगान् धननिचयं प्रदिशामि मेदिनीं च मयि ललने यथा सुखं त्वं त्वयि च समेत्य ललन्तो बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहरमया सह भीरुकाननानि इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे विंशः सर्गः।